ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य संज्ञाप्रकरणे स्मः। तस्य प्रकरणस्य 18 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तावत् केचन विषयाः एवं पठिताः। तत्र उच्चारणस्थानानां विषये अस्माभिः पठ्यमानं वर्तते। नाम ये वर्णाः वर्तन्ते तेषां वर्णानां किं किम् उच्चारणस्थानं भवति इति अस्माभिः पठ्यमानं वर्तते। अतः तत्र उच्चारणस्थानानि कानिचन अस्माभिः ह्यः पठितानि। तत्र विशेषेण उपूपधमानीयानाम् औष्ठौ इति शिक्षावचनं यत् अर्थतः सङ्गृहीतं तद्, किञ्च ततः उपूपधमानीयानाम् औष्ठौ इति पठितं खलु। एवं सत्यं। ततः परं तत्र कश्चन विशेषः अपि उक्तः आसीत्। ऋलुक् इत्यस्मिन् सूत्रे ल इत्यस्य वर्णस्य उच्चारणस्थानविषये अपि विशिष्टा काचित् चर्चा प्रवृत्ता आसीत्। ततः परम् अस्माभिः नाम लुतुलसानां कथं सूत्रम् उच्चारणीयं, लुतुलसानां दन्ताः। इतः परं वयम् एवमेव शुद्धम् उच्चारणमेव करिष्यामः। एतावत्पर्यन्तं लृ अथवा लृ अथवा लृ एवं रीत्या यदुच्चारणं कृतं तदुच्चारणं तु त्याज्यं। किमर्थं त्याज्यं? तत्र कश्चन विचारः विस्तरेण अस्माभिः गतपाठे कृतः एव। यदि भवतां पुनः संशयः तत्र जायेत, पुनः तत्पाठं वयं श्रोतुं शक्नुमः। विशेषेण अकःसवर्णे दीर्घः इति सूत्रपठनसमये अपि तत्र ल वर्णस्य कश्चन भेदः अथवा किञ्चन रहस्यम् अस्माभिः तदा ज्ञातं भविष्यति। सद्यः एतावत् पर्याप्तं। ततः परम् उपूपधमानीयानाम् औष्ठौ इति ञमाणनानां नासिका च इति एदैतोः कण्ठतालु इति ओदौतोः कण्ठोष्ठम् इति वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य इति स्थानानि, नाम इमानि उच्चारणस्थानानि अस्माभिः पठितानि। वयं कस्य वर्णस्य किं किम् उच्चारणस्थानं भवति इति एषः विषयः तु अस्माभिः स्फुटीकृत एव। परन्तु तत्र कश्चन विचारः अस्माभिः क्रियमाणः वर्तते। यद्यपि यः विचारः अधुना क्रियमाणः वर्तते सः उद्ग्रन्थस्थः विचारः भवति इति गतपाठे अपि उक्तमेव आसीत्। तथापि भवत्सु येषां सामान्यज्ञानं तत्तत्सूत्रस्य अत्र विचार्यमाणस्य वर्तते ते अत्र पूर्णतया अवगमनं कदाचित् कर्तुं शक्नुयुः। येषाम् अत्र आंशिकं ज्ञानम् अथवा न्यूनं ज्ञानं वर्तते ते तावत् तत्र श्रवणेन कञ्चन वा लाभं तु निश्चयेन प्राप्स्यन्ति एव। अस्तु, एवं तर्हि 19 एषः पाठः अद्यतनः भवति। अद्यतनः अस्माभिः 19 पाठः पठ्यते। तत्र एवं रीत्या कश्चन पूर्वपक्षः उत्थापितः आसीत्। नाम जिज्ञासाद्वयम् अथवा प्रश्नद्वयं तत्र पृष्टम् आसीत्। ननु किमिह तुल्यास्य सूत्रे यत्किञ्चित् स्थानसाम्यं विवक्षितम् उत यावत् स्थानसाम्यम् इति।
अग्रे उक्तं न तावदाद्यः तथा सति इकारस्य एकारस्य च तालुस्थानकतया सावर्ण्यापत्तौ इति। नाम सावर्ण्यापत्तौ किं किं भविष्यति अग्रे तत्तु वक्ष्यते। एतावान् विषयः पठितः आसीत्। इदानीं भवत्येवेत्यत्र इत्यतः अस्माभिः अग्रे व्याख्यातुः एषा पङ्क्तिः पठनीया वर्तते, अथवा यः विचारः एतेन अत्र क्रियमाणः वर्तते तद्विषये वयम् अत्र समन्वयनं करिष्यामः अग्रे पङ्क्तीनां। समीचीनं। तर्हि किं कथयति? नाम किञ्चित् नाम तत्र वर्णेषु येषां वर्णानां तत्र उच्चारणस्थानद्वयं वर्तते, ततः कस्यचित् एकस्य उच्चारणस्थानं गृहीत्वा केनचित् अन्येन सह तस्य उच्चारणस्थानसमानतां वयं किं वक्तुं शक्नुयामः वा? अथवा नैव, पूर्णतया एव तत्र उच्चारणस्थानसाम्यम् अपेक्षितम्। तत्र यथा कस्यचित् वर्णस्य उच्चारणस्थानं कण्ठः, अपरस्य उच्चारणस्थानं कण्ठतालु, तर्हि तत्र कण्ठतालु यस्य उच्चारणस्थानं वर्तते तस्मात् उच्चारणस्थानात् यत्किञ्चित् नाम किञ्चित् केवलं किञ्चित् नाम किञ्चिदिव भागं स्वीकृत्य, कण्ठभागम् एव स्वीकृत्य, कण्ठः इति उच्चारणस्थानं स्वीकृत्य एव तेन प्रथमेन सह तस्य वयं किं तत्र साम्यं वक्तुं शक्नुयामः वा? तद्बलेन तत्र सवर्णसंज्ञां कथयितुं शक्नुमः वा इति प्रथमः यः प्रश्नः तत्र उत्थापितः, तस्य प्रथमस्य प्रश्नस्य कृते उक्तं न तावदाद्यः तथा न भवति। कुतः न भवति? तत्र किमुक्तमासीत्? तथा सति इकारस्य एकारस्य च तालुस्थानकतया, एवं खलु? इ इत्यस्य कः किम् उच्चारणस्थानं? इचु यशानां तालु इति उच्चारणस्थानं वर्तते। एकारस्य च, एकारस्य उच्चारणस्थानं किं? कण्ठतालु इत्यस्ति खलु? एदैतोः कण्ठतालु इत्युक्तं खलु? अतः अनयोः यत्किञ्चित् स्थानसाम्यम् आदाय, इकारस्य तु पूर्णतया तालु इत्येव उच्चारणस्थानं वर्तते, परन्तु एकारस्य तत्र उच्चारणस्थानं यद्भवति तद् तत्र कण्ठतालु इति भवति। केवलं तालु इत्येव न, केवलः कण्ठः इत्यपि न, तत्र तालु इति उच्चारणस्थानं, कण्ठतालु इति उच्चारणस्थानं भवति। तर्हि वयम् अत्र सवर्णसंज्ञां वक्तुं, सवर्णसंज्ञा केन उच्यते? तुल्यास्य प्रयत्नं सवर्णं सवर्णसंज्ञायाः निष्पादनाय इकारस्य एकारस्य च तत्र सवर्णसंज्ञां वक्तुं न शक्नुमः। यदि नाम यत्किञ्चित् स्थानसाम्यम् आदायापि अस्माभिः तत्र तुल्यास्य सूत्रे साम्यम् उच्येत, नाम सवर्णता यदि उच्येत तुल्यास्य सूत्रेण, तर्हि इकारस्य एकारस्यापि तालुस्थानतया सावर्ण्यापत्तौ, नाम सवर्णसंज्ञा स्यात्। तेन का हानिः तद् अग्रे वदन्नस्ति। सावर्ण्यापत्तौ भवत्येव इत्यत्र इकारात् एकारे परे सवर्णदीर्घापत्तेः इति प्रयोगः अस्ति कश्चन। कः प्रयोगः? सः प्रयोगः एतेन स्थूलाक्षरैः अपि अत्र टङ्कितः वर्तते सम्पादकेन अथवा लेखकेन, तथा सः प्रयोगः लिखितः वर्तते इति तत्र अवगन्तव्यम्। कथं? भवत्येव, तत्र सन्धिः यदि कर्तव्यः, वस्तुतः तु तत्र यणसन्धिः भवति इति वयं जानीमः। तत्र भवति एव इकः स्थाने यण स्यात् अचि। भवति इत्यस्य यः इ इति वर्णः वर्तते तस्य स्थाने तत्र य इति आयाति। अतः भवत्य एव मेलनेन भवत्येव इति भवति इति वयं जानीमः। परन्तु भवति इत्यत्र इति पदस्य अन्ते यः इ इति वर्णः वर्तते, एव इति पदस्य च आदौ यः ए इति वर्णः वर्तते,
तयोः उभयोः सवर्णसंज्ञा स्यात् यदि तत्र यत्किञ्चित् स्थानसाम्यम् आदायापि सावर्ण्यत्वम् अथवा साम्यम् अस्माभिः उच्येत। कुतः? यतः एव इत्यत्र विद्यमानः यः एकारः तस्य उच्चारणस्थानं तालु अपि वर्तते, कण्ठः अपि वर्तते। अतः तालुधर्मं पुरस्कृत्य, किञ्चिदिव तालुधर्मं पुरस्कृत्य तत्र भवति इत्यनेन तालु इत्यत्र विद्यमानेन तालुस्थानीयेन इकारेण सह तस्य सवर्णसंज्ञा यदि उच्येत तर्हि कथयति किं स्यात्? इकारात् एकारे परे, नाम भवति इति ईवर्णः यः वर्तते ततः एकारे परे सवर्णदीर्घापत्तेः, नाम सवर्णदीर्घः स्यात्। तर्हि सवर्णदीर्घः केन स्यात्? अकः सवर्णे दीर्घः। तेन प्रकृते सवर्णदीर्घे सति पूर्वपरयोः स्थाने सवर्णदीर्घः एव स्यात्। स च कः? तत्र ए इति स्यात्। तर्हि अनिष्टः प्रयोगः स्यात्। किं? भवतेव इति प्रयोगः तु कः अपेक्षितः? भवत्येव इति अपेक्षितः। अपि च सावर्ण्यत्वम् अस्ति तत्र, एतदपि स्मर्तव्यं। तर्हि सावर्ण्यत्वेन दीर्घभेदः यः कोऽपि आगन्तुं शक्नोति। एकारस्य दीर्घोऽपि आगन्तुं शक्नोति, इकारस्य दीर्घोऽपि आगन्तुं शक्नोति। भवतीव अथवा भवतेव इति अनिष्टप्रयोगः स्यात्। साक्षात् यथा सवर्णदीर्घस्य अन्यद् उदाहरणं पश्यन्तु। दैत्य अरि, पूर्वपदस्य अन्तिमः स्वरः कः? अ। दैत्य इत्यत्र अरि इत्यस्य आद्यः स्वरः कः? अ। इत्यनयोः द्वयोः अपि स्थाने सवर्णदीर्घः यः भवति सः भवति आ इति। अतः दैत्य अरि इति मेलने दैत्यारि यथा भवति, नाम तत्र अकः परतः सवर्णः तत्सवर्णः वर्तते। नाम अकः दैत्य इत्यत्र विद्यमानः यकारोत्तरवर्ती अकारः अक्, ततः परः सवर्णः कः? अरिः इत्यस्य विद्यमानः अकारः। अतः तयोः उभयोः अपि स्थाने सवर्णदीर्घापत्तिः स्यात्। सवर्णदीर्घः नाम यथा तत्र सवर्णदीर्घः भवति तद्वद एव अत्रापि इकारस्य एकारस्य च उभयोः सवर्णसंज्ञायां सत्यां सवर्णदीर्घः स्यात्। भवतीव इति वा भवतेव इति वा पूर्वपरयोः स्थाने कश्चन दीर्घ एकादेशः स्यात्। अनिष्टः प्रयोगः स्यात्। प्रयोगः तु कः अपेक्षितः? भवत्येव इत्येव अपेक्षितः। समीचीनम्। अतः एवं यत्किञ्चित् स्थानसाम्यं स्वीकर्तुं न शक्यते भोः, तेन अनिष्टता जायते। अतः तत्र यावत् स्थानसाम्यं स्वीकर्तव्यं स्यात् तदपि स्वीकर्तव्यं वा न वा इति तु अग्रे ज्ञास्यते। यत्र द्वितीयः पक्षः एतेन आरब्धः द्वितीयस्य पक्षस्य यत्र आरम्भः करिष्यते तत्रैव स्फुटीभविष्यति। भवतु नाम अग्रे किं कथयति? न च एकारस्य वर्णसमाम्नाये पाठसामर्थ्यात् किल इकारेण न सावर्ण्यम् इति वाच्यम्। एकारपाठस्य अक इक उक इति प्रत्याहारेषु एकारग्रहणनिवृत्त्यर्थसम्भवात्। तत्र पूर्वपक्षी इतोपि तत्र नाङ्गीकुर्वन्नस्ति। सः इतोपि तत्र कथयन् अस्ति, भोः सत्यं यद्यपि भवता सम्यक् उक्तम् अत्र सवर्णदीर्घः स्यात् इति, तर्हि कथयति न च एकारस्य वर्णसमाम्नाये पाठसामर्थ्यात् एकारेण एव सामर्थ्यमिति वाच्यम्। पाठसामर्थ्यात् इकारेण न सावर्ण्यम् इति वाच्यं। नाम अत्र यत्किञ्चित् साम्यम् आदाय भवता साम्यम् उच्यतां। नाम यत्किञ्चित् स्थानसाम्यं आदाय तत्र नाम सवर्णसंज्ञा उच्यताम्। इकारस्य एकारस्य च सवर्णसंज्ञा तत्र उच्यतां, परन्तु तत्र सर्वत्र न भविष्यति। नाम एषः नियमः भवतु, नाम तत्र इकारस्य अपि च इकारस्य एकारेण सह यत्किञ्चित् साम्यम् आदाय
इत्यस्य निवृत्तिः प्रकारान्तरेण अपि भवितुम् अर्हति इति कथयन्नस्ति अग्रे, परन्तु सा तत्प्रकारान्तरं तत्र भवेत् वा न वा इत्यपि चिन्त्यमानमस्ति अधुना। आदौ पङ्क्तेः अर्थं पश्यन्तु। न च एकारस्य, न च इत्यनेन किं वक्तुम् इष्टम् अथवा कस्य विचारस्य आरम्भः अत्र विवक्षितः इति चेत् एवं न वक्तव्यं। कथं न वक्तव्यं तद् अग्रे कथयन्नस्ति। किम् एकारस्य वर्णसमाम्नाये, नाम वर्णसमाम्नाये इति नाम केषां वर्तते इति पूर्वं किमुक्तमासीत्? प्रत्याहारसूत्राणां वर्तते। नाम अय्युण इत्यतः आरभ्य लण् इति सूत्रं यावत् 14 सूत्राणि यानि वर्तन्ते तेषां वर्णसमाम्नायः इति व्यवहारः। समीचीनं। न च एकारस्य वर्णसमाम्नाये नाम वर्णसमाम्नाये नाम प्रत्याहारसूत्रेषु एव पाठसामर्थ्यात्, नाम तत्र तेषां पाठः कृतः वर्तते खलु, पृथक्तया पाठः कृतः वर्तते खलु। इकारेण न सावर्ण्यम् इति वाच्यं, नाम इकारेण सह तस्य सावर्ण्यं न भवति इति न वक्तव्यं। कुतः? एतेषां कस्य एकारस्य वर्णसमाम्नाय पृथक्तया तत्र पाठः कृतः, अतः इकारस्य एकारस्य च सवर्णसंज्ञा न भवति इति न वक्तव्यम्। एवं खलु? तत्र उच्यते यदि इकारस्य एकारस्य च यदि सवर्णसंज्ञा स्यात् तर्हि तु इकारेण एव एकारस्यापि ग्रहणं स्यात्। यथा वयम् अकारं पठामः, प्रत्याहारसूत्रेषु अकारेण तत्र दीर्घस्य अपि अकारस्य ग्रहणं भवति, प्लुतस्यापि अकारस्य ग्रहणं भवति, आ इत्यस्यापि ग्रहणं भवति, अ इत्यस्यापि ग्रहणं भवति। अयं विषयः पूर्वं चर्चितः वर्तते। अणुदित्सवर्णस्य च प्रत्ययः इत्यत्रापि चर्चयिष्यते इति मया उक्तमेव। अतः न च तथा वाच्यमिति, नाम तथा न कथनीयम् इति कथयति। किं न कथनीयं? पक्षः अवगतः वा? पुनः श्रूयताम्। नाम तत्र यथा अकारेण दीर्घादीनाम् आकाराणां ग्रहणं भवति, अतः प्रत्याहारसूत्रेषु एकः एव अ इति वर्णः पठितः। एवमेव तत्र एकारस्य विषये अपि तथा कर्तुं शक्यते स्म खलु सूत्रकारेण। यदि एकारः अस्य इकारस्य सवर्णी अभविष्यत् तर्हि अस्य एकारस्य पाठं पृथक्तया किमर्थं करोति स्म? क्व? प्रत्याहारसूत्रेषु इकारमात्रमेव पठति स्म, तावदेव। यतः इकारस्य यदि एकारः सवर्णी भवति इति यदि अभीप्सितं स्यात्, इति यदि इष्टं स्यात् सूत्रकारस्य, तर्हि सः प्रत्याहारसूत्रेषु इ इत्येव पठेत्। तेनैव तस्य सवर्णस्य ए इत्यस्यापि ग्रहणं भवति स्म। एवं खलु? इति विषयः अरुणोदितसवर्णस्य च प्रत्ययः इत्यत्र पठिष्यते। नाम कथं वर्णाः स्वसवर्णिनः गृह्णन्ति इति। अतः परन्तु तथा न कृतं सूत्रकारेण पृथक्तया ए इति वर्णः पठितः तत्र क्व? प्रत्याहारसूत्रेषु। अतः तत् कथयन्नस्ति वर्णसमाम्नाय पाठसामर्थ्यादेव इकारेण न सावर्ण्यम्, अतः इकारेण सह अस्य एकारस्य तत्र सावर्ण्यं न भवति इति न वक्तव्यम् इति कथयन् अस्ति। नाम वस्तुतः अयं प्रयासः केनचन कृतः। कः प्रयासः? नाम तत्र वस्तुतः यत्किञ्चित् स्थानसाम्यम् आदाय तत्र वर्णसाम्यं न भवति इति तत्र एतादृश तत्र व्याख्यानस्य अपेक्षा एव नास्ति। तत्र भवन्तः साक्षात् एतत् द्रष्टुं शक्नुवन्ति यत् अत्र एकारस्य पाठः पृथक्तया कृतः वर्तते। तेन पृथक्तया एकारस्य पाठेन एव इदं ज्ञायते यत् प्रकृते इकारस्य एकारः सवर्णी नास्ति। भवतु नाम तस्य यत्किञ्चित् स्थानसाम्यं, पूर्णतया स्थानसाम्यं नास्ति चेदपि तत्र इकारस्य एकारः सवर्णी न भवति इति न वक्तव्यम् इति कथयति सिद्धान्ति तस्य कृते। कुतः? अग्रे कथयति। एकारपाठस्य अक्, इक्, उक् इति प्रत्याहारेषु एकारग्रहणनिवृत्त्यर्थत्वसम्भवात् इति। नाम एकारः तत्र व्यर्थः इति भवता कथम् उह्यते?
नाम एकारः प्रत्याहारसूत्रेषु व्यर्थः वर्तते, व्यर्थः सन् नाम तस्य भिन्नं प्रयोजनं किमपि नास्ति, अतः भिन्नं प्रयोजनं किमपि नास्ति, अतः एतत् प्रयोजनाय एव तत् पठितं वर्तते यत् तत्र इकारेण एकारस्य ग्रहणं न भवतु इति न, तस्य तु भिन्नानि अन्यानि अपि प्रयोजनानि वर्तन्ते। कानि? अर्थात् पश्यन्तु, एकारपाठस्य अक् इक् उक् इति प्रत्याहारेषु एकारग्रहणनिवृत्त्यर्थसम्भवात् इति। नाम एते ये प्रत्याहाराः वर्तन्ते, के प्रत्याहाराः? अक् इति प्रत्याहारः, इक् इति प्रत्याहारः, उक् इति च प्रत्याहारः। नाम एषु प्रत्याहारेषु एकारग्रहणनिवृत्त्यर्थसम्भवात्, नाम एषु प्रत्याहारेषु एकारस्य ग्रहणं यथा न स्यात् तदर्थम् अत्र एयोच् इत्यस्मिन् सूत्रे, एयोङ् इत्यस्मिन् सूत्रे एकारपाठः कृतः वर्तते इति। एवं खलु? यदि एकारपाठः एव न क्रियेत समीचीनं, तर्हि इकारेणैव तस्य ग्रहणं स्यात् यदि तं सिद्धान्तं यदि अङ्गीकुर्यामः। कं सिद्धान्तं? नाम यत्किञ्चित् स्थानसाम्यम् आदाय तत्र सावर्ण्यं, तर्हि तु तस्य एकारस्य अन्तर्भावः अक् इत्यत्रापि स्यात्, इक् इत्यत्रापि स्यात्, उक् इत्यत्र तु न स्यात्। परन्तु अकि इकि उकि इत्यत्र कुत्रापि एकारः नापेक्षितः, अत्र तस्य अन्तर्भावः एव न भवतु, तदर्थम् एकारः तत्र पृथक्तया गृहीतः, अर्थात् पृथक्तया तत्र एयोङ् इत्यस्मिन् सूत्रे पठितः। अतः एयोङ् इत्यत्र यदा एकारः पठ्यते तर्हि अक् इति प्रत्याहारे तु सूत्रान्तस्य अन्तर्भावः न भवितुम् अर्हति, इक् इत्यत्रापि सर्वथा न भवितुम् अर्हति, उक् इत्यत्रापि कथञ्चिदपि तस्य अन्तर्भावः न भवितुम् अर्हति। अतः तस्य भोः अन्यत्र प्रयोजनं वर्तते। अक् इक् उक् इत्यादिषु तत्र नाम प्रत्याहारेषु एकारस्य अन्तर्भावः यथा न स्यात् तदर्थं तत्र एकारः पठितः वर्तते इति। अतः तत्र वर्णसमाम्नाय नाम प्रत्याहारसूत्रेषु एकारः पृथक्तया पठितः इति कृत्वा सः इकारस्य सवर्णी न भवति इति न वक्तव्यम् इति कथयन्नस्ति अत्र एषः। नाम इति न वक्तव्यं, वस्तुतः सः तत्र नाम इकारस्य तस्य यत्किञ्चित् स्थानसाम्यम् आदाय एकारस्य अपि ग्रहणं भवितुम् अर्हति, परन्तु तथा न कर्तव्यम् इति सिद्धान्तः तत्र ज्ञातव्यः इति कथयन्नस्ति। कुतः? यतः अन्यथा भवत्येव इत्यस्मिन् प्रयोगे तत्र अनिष्टता भविष्यति। भवत्येव इति शिष्टप्रयोगः वर्तते। नाम तत्र भाष्यादिषु भाष्यकारादिभिः अन्यैरपि आप्तैः शिष्टैः एषः प्रयोगः व्यवहृतः वर्तते। अतः भवत्येव एतादृशः प्रयोगाः एव तत्र ज्ञापयन्ति यत् तत्र यत्किञ्चित् स्थानसाम्यम् आदाय सावर्ण्यं वक्तुं न शक्यते इति कश्चन विचारः अत्र उपस्थापितः। समीचीनम्। अतः नाम भवत्येव इति प्रयोगः न सिद्ध्यति, तत्र अनिष्टता भवति इति कृत्वा एव तत्र यत्किञ्चित् स्थानसाम्यम् आदाय इकारस्य एकारस्य च सवर्णसंज्ञा वक्तुं न शक्यते इति एतावता चिन्तितस्य विवरणस्य अस्माभिः व्याख्यानं कृतम् आसां पङ्क्तीनां च विषये ज्ञातम्। अस्तु, अग्रे किं कथयति? किञ्च इतोपि एकं विचारम् अत्र कथयन्नस्ति। वकारलकारयोः दन्तस्थानसाम्येन, एवमेव वकारस्य लकारस्यापि यत्किञ्चित् स्थानसाम्यमादाय तत्र सवर्णसंज्ञा न वक्तव्या, सवर्णत्वं न वक्तव्यम् इति। पश्यन्तु, वकारस्य उच्चारणस्थानं किं? वकारस्य दन्तोष्ठं। समीचीनं। लकारस्य उच्चारणस्थानं किं? लुतुलसानां दन्ताः इति तस्य उच्चारणस्थानं दन्तः वर्तते। तर्हि लकारस्य तु पूर्णतया दन्तः इति दन्ताः उच्चारणस्थानरूपाः भवन्ति। वकारस्य दन्तोष्ठं, वकारस्य दन्ताः अपि उच्चारणस्थानरूपाः वर्तन्ते। अपि च
तत्र ओष्ठौ अपि उच्चारणस्थानभूतौ भवतः समीचीनम्। अतः किं कथयति, किञ्च वकारलकारयोः दन्तस्थानसाम्येन, नाम दन्तस्थानसमानता वर्तते इति कृत्वा सावर्ण्यापत्तौ, नाम सावर्ण्यस्य आपत्तिः जायते, आपत्तिर्नाम प्राप्तिः, सावर्ण्यस्य आपत्तौ सत्यां किं स्यात्, तोर्लिः इत्यत्र, तोर्लिः इति एकं सूत्रं वर्तते, समीचीनं, परसवर्णत्वं तेन क्रियते। तोर्लिः इत्यत्र लकारेण वकारस्यापि ग्रहणात्, नाम तोः लिः, तोः इति तुः इत्यस्य शब्दस्य तत्र पञ्चम्यन्तं भवति, लि इति सप्तम्यन्तं वर्तते, समीचीनम्। अतः तत्र तोर्लि इत्यत्र लकारेण वकारस्यापि ग्रहणात्, यतः इदानीं यत्किञ्चित् स्थानसाम्यमादाय यदि तत्र सवर्णसंज्ञां कुर्मः तर्हि एकः सवर्णी अपरस्य सवर्णिनः ग्रहणं कारयिष्यति एव खलु, ग्रहणकशास्त्रबलात् ग्रहणकशास्त्रम् अग्रे आगमिष्यति इति पूर्वम् उक्तमेव वर्तते, किम्, अणुदितसवर्णस्य च प्रत्ययः। अतः लकारेण वकारस्यापि ग्रहणात् कथयति, तद्वान् इत्यत्र एकः प्रयोगः वर्तते, कः, तद्वान्, तद् अस्य अस्ति अथवा तद् अस्मिन् अस्ति इत्यस्मिन् अर्थे तद्वान् इति प्रयोगः सिद्ध्यति। यथा बलवान्, प्रज्ञावान्, एतादृशाः प्रयोगाः मतुप्रत्ययान्ताः सिद्ध्यन्ति, तद्वत् तद्वान् इत्यपि मतुप्रत्ययान्तः प्रयोगः अथवा मतुप्रत्ययान्तं तत्र रूपं वर्तते। तर्हि किं स्यात्, तद्वान् इत्यत्र दकारस्य परसवर्णापत्तिः, एवं खलु, नाम पश्यन्तु, यदि यत्किञ्चित् स्थानसाम्यमादाय वयं सवर्णत्वं वदामः तर्हि तेन तकारलकारयोः अपि सवर्णसंज्ञा भवति। किमुक्तवान्, तोर्लि इत्यनेन लकारेण तोर्लि इत्यत्र लकारेण वकारस्यापि ग्रहणं भवेत्, एवं खलु। तर्हि तद्वान् इत्यत्र तत्र तद्वान् त इति व्यञ्जनात् परः अकारः वर्तते, तस्मात् अकारात् परः द इति वर्णः वर्तते, तस्मात् द इति वर्णात् परः व इति वर्णः वर्तते, समीचीनम्। इदानीम् अत्र यः व इति वर्तते सः इदानीं ल अपि अस्ति एव, कस्य दृष्टौ, तोर्लि इत्यस्य दृष्टौ। तोर्लिः इति किं कथयति, नाम तदेव तवर्गस्य लकारे परतः परसवर्णः भवति। अस्य प्रसिद्धम् उदाहरणं दृष्टं स्यात् भवद्भिः, तद् लयः तल्लयः, तत्र तद् इत्यस्य दकारस्य परसवर्णः भवति, नाम लयः इति लकारः वर्तते खलु, सः लकारः एव तस्य दकारस्य स्थाने अपि परसवर्णत्वेन आगच्छति। अतः तल् लयः तल्लयः इति भवति, तच्च तोर्लि इत्यनेन सूत्रेण सम्भवति। एवञ्च यत्किञ्चित् स्थानसाम्यमादाय यदि वयं सवर्णसंज्ञायाः निर्णयं कुर्मः तर्हि तद्वान् इत्यत्रापि तद् वान् इत्यवस्थायां तत्र वान् इत्यस्य यः वकारः वर्तते तस्य वकारस्य तत्र लकारेण सह यत्किञ्चित् स्थानसाम्यमादाय सवर्णत्वात्, नाम सवर्णसंज्ञात्वात् तत्र किं स्यात् इति चेत्, तोर्लि इत्यनेन प्रकृते लि नाम लकारेण तद्वान् इत्यस्य वकारस्यापि ग्रहणं स्यात्, एवं खलु। तर्हि तोर्लि इति सूत्रम् अत्र तद्वान् इत्यत्र दकारात् परं तत्र वान् इत्यस्य यः वकारः अस्ति तस्मिन् वकारे लकारे च भेदमेव न पश्येत्। कुतः, सवर्णत्वम् अस्ति खलु, सवर्णत्वं नाम अभिन्नं सदृशं तुल्यम्, अतः तद्वान् इत्यत्र विद्यमानः वकारः इदानीं लकारः अपि अस्ति, एवं खलु। तर्हि तोर्लि इत्यस्य कृते तत्र वकारे परतः लकारः अपि दृश्यते, कुतः, सवर्णत्वम् अस्ति खलु उभयोः। अतः तादृश वकारेण लकारेण सवर्णसंज्ञकं तादृश लकारेण सवर्णसंज्ञके वकारे परतः प्रकृते
तद् इत्यस्य दकारस्यापि परसवर्णत्वं स्यात्। तथा चेत् तद् लयः इतिवत् प्रकृतेपि तद्वान् इत्यत्र तद् इत्यस्य दकारस्य स्थाने परसवर्णत्वात् तत्र व इति वर्णः एव आगच्छेत्, अथवा ल इति वर्णः अपि परसवर्णत्वेन आगच्छति। कुतः? यतः तस्य सदृशः एव अस्ति खलु सः वर्णः इति कृत्वा तत्र तल् वान् इति तल्वान् इति अनिष्टः प्रयोगः स्यात्। यदि व इत्येव तत्र परसवर्णत्वेन आगतः तर्हि तौवान् इति अनिष्टप्रयोगः स्यात्। तल्वान् तल्वान् तौवान् इत्यादीनि अनिष्टानि प्रयोगानि अत्र प्रसूयेरन् प्रतिप्रसूयेरन् अर्थात् उत्पद्येरन् तन्मा भवतु। अतः एतदर्थं तत्र यत्किञ्चित् स्थानसाम्यम् आदाय तत्र सवर्णसंज्ञायाः निर्णयः न कर्तव्यः इति तत्र विविधैः उदाहरणैः अस्माकं कृते बोधयन्नस्ति। नाम यत्किञ्चित् स्थानसाम्यम् आदाय यदि भवन्तः तत्र सवर्णसंज्ञायाः निर्णयं करिष्यन्ति तर्हि एवं रीत्या समस्याः उत्पत्स्यन्ते इति। समीचीनं। अग्रे कथयति यवलपरे यवलाः वा इत्यत्र लकारग्रहणं तु यथासङ्ख्यार्थं भविष्यति। अस्यां पङ्क्तौ कः अभिप्रायः अस्य अभीष्टः वर्तते इति चेत् तत्र एकं वार्तिकम् अस्ति, अस्माभिः अग्रे पठिष्यते। इदं वार्तिकं तावत् तत्र हल्सन्धिप्रकरणे वयं पठिष्यामः। तत्रापि हेमपरे वा इत्यस्य सूत्रस्य प्रपञ्चे एव अग्रे इदं वार्तिकं पठ्यते। विशिष्य मोराजिसमः क्वौ इति एकं सूत्रं हल्सन्धिप्रकरणे आगमिष्यति, तत्र पठिष्यामः। तत्र यवलपरे यवला वा इति वक्तव्यम् इति वार्तिकं पठ्यते। तस्य वार्तिकस्य कः अर्थः इति चेत् यवलपरे हकारे परे मस्य यवलाः वा स्युः इत्यर्थः। क्रमशः तत्र उदाहरणानि उदाह्रियन्ते, तानि इत्थं भवन्ति। किं ह्यः किवं फलयति किं फलयति किलं ह्लादयति किं ह्लादयति इति इमानि तत्र उदाहरणानि पठ्यन्ते। तत्र कथयन्नस्ति, किं कथयति पश्यन्तु। यवलपरे यवला वा इत्यत्र लकारग्रहणं तु यथासङ्ख्यार्थं भविष्यति इति। नाम पश्यन्तु, यवलपरे यवला, इदानीम् अस्माभिः अधुनैव किं चिन्तनं कृतं, नाम यत्किञ्चित् स्थानसाम्यम् आदाय तत्र अस्माभिः सवर्णसंज्ञायाः निर्णयः न कर्तव्यः इति। तर्हि तत्र पूर्वपक्षी एव कथयन्नस्ति। तत्र किं कथयन्नस्ति, नाम यवलपरे यवलाः वा इति। तत्र तस्य उदाहरणानि यदि पश्यन्ति, यस्य बुद्धौ किञ्चित् सन्ति, नाम उदाहरणानां सिद्धिः यस्य बुद्धौ ईषद्वा वर्तते, अथवा तस्य वार्तिकस्य अर्थः यस्य ईषद्वा वर्तते बुद्धौ, सः तत्रत्यं विचारं तत्सम्बद्धं विचारम् अत्र अवगन्तुं पारयेत् इति अहं चिन्तयामि। अन्यथा शृण्वन्तु तावदेव। तर्हि अत्र किं कथयन्, यवलपरे यवला वा इत्यत्र लकारग्रहणं, नाम यवलपरे यवला वा इत्यत्र लकारग्रहणं कृतं वर्तते खलु। यवला इत्यत्र ला वर्तते, एवमेव यवला इत्यत्रापि लकारग्रहणं कृतं वर्तते। तर्हि तस्य लकारग्रहणस्य पृथक्तया प्रयोजनं कुतः? यतः वकारेण स्थानसाम्यवशात् वकारेणैव लकारस्यापि खलु ग्रहणं भविष्यति। अतः तत्र यवे परे यवपरे यवा यवौ यवपरे यवौ वा इति वा तत्र वार्तिकं वक्तुं शक्यते खलु, यदि यत्किञ्चित् स्थानसाम्यम् एव वक्तुम् इष्यते इति चेत् सत्यं तथा वक्तुं शक्येत, परन्तु यत्किञ्चित् स्थानसाम्यं नेष्टम् एव वर्तते इति। अतः कथयति इत्यत्र लकारग्रहणं तु यथासङ्ख्यार्थं भविष्यति। तथापि तत्र लकारग्रहणं यत् कृतं वर्तते तद् यथासङ्ख्यानुदेशसमानाम् इत्यस्य नियमस्य प्रवृत्त्यर्थं भविष्यति। तेन यकारे परे अनुनासिकः यकारः एव भविष्यति, यकारे परे हकारे, एवमेव लकारे परे वकारे परे हकारे अनुनासिकः व
इत्येव वर्णः भविष्यति मकारस्य स्थाने। एवमेव अनुनासिके लकारे परतः नैव लकारे परे हकारे परतः अनुनासिकः ल इत्येव वर्णः भविष्यति मकारस्य स्थाने। अतः तस्य तु प्रयोजनं यथासङ्ख्यात्वेन स्वीकर्तुं शक्यते। परन्तु तत्रापि यदि वयं नाम यत्किञ्चित् स्थानसाम्यम् आदाय यदि वकारेणैव लकारस्यापि ग्रहणं कुर्मः तर्हि तत्र नाम वकारेणैव लकारस्य ग्रहणे सति तत्र अपेक्षितस्य अर्थस्य उत्पत्तिः भवितुं अर्हिष्यति इति कथयन्नस्ति एषः। परन्तु वस्तुतः सिद्धान्ततया नेयं पङ्क्तिः अत्र उच्यमाना वर्तते। नाम एवं यदि उच्यते तर्हि दोषाः सन्ति भोः। दोषः नाम तदेव तद्वान् इत्यादीनि रूपाणि तत्र न सिद्ध्यन्ति इति अत्र अर्थः अस्ति एतेन कथ्यमानः। एतं विषयम् अत्र अहं पुनः भवतां कृते जागरूकं कुर्वन्नस्मि। यवलपरे यवला वा इति यत् कथयन्नस्ति, यः या पङ्क्तिः मया यवलपरे यवला इति व्याख्याता अधुनैव सम्यक्तया यवलपरे यवलाः वेति वाच्यम् इति पठनानन्तरमेव एषा पङ्क्तिः अवगन्तुं शक्यते। तत्रापि हल्सन्धिप्रकरणे हेमपरे वा इति सूत्रादारभ्य मोराजिसमः क्वौ यथासङ्ख्यमनुदेशसमानम् इति सर्वम् अवगत्य ततः परं वार्तिकस्य अर्थम् अवगत्य एव अत्र भवन्तः व्याख्यात्रा किं वक्तुम् इष्यते इति वक्तुं कदाचित् शक्नुयुः। अन्यथा भवद्बुद्धौ कश्चन वा संस्कारः निश्चयेन एतेन भविष्यति। अग्रे गत्वा एषा पङ्क्तिः स्पष्टा भविष्यति। अस्तु, अग्रे किं कथयति? अपि च एतत् शृण्वन्तु भवन्तः, ध्यानेन शृण्वन्तु। मया पूर्वमपि उक्तमेव अस्ति, इदं निश्चयेन भवतां प्रयोजनाय भवति इति। कुतः? यतः वस्तुतः एते विचाराः तत्र प्रौढविचाराः सन्ति, उद्ग्रन्थस्य विचाराः क्रियमाणाः वर्तन्ते। अतः ततः पूर्वं बहवः विषयाः ज्ञातव्याः भवन्ति। परन्तु मया यथा गतपाठेपि उक्तम्, एतादृशाः शास्त्रार्थपराः विचाराः अवश्यं श्रोतव्याः। कश्चन संस्कारः जायते। भवतु। अग्रे किं कथयन्नस्ति तत् पश्यामः। अग्रे कथयति न द्वितीयः इति। कः न द्वितीयः इति चेत् पक्षद्वयं तत्र उद्भावितं खलु। प्रथमायामेव पङ्क्तौ उपरि पश्यन्तु, ननु इति वचनेन किमुक्तं? ननु किमिह तुल्यास्य सूत्रे यत्किञ्चित् स्थानसाम्यं विवक्षितम् इति एकः पक्षः, उत यावत् स्थानसाम्यम् इति द्वितीयः पक्षः। अतः प्रथमस्य तु निरासः कृतः। निरासः नाम न, इदं न युज्यते। नाम यत्किञ्चित् स्थानसाम्यमादाय तत्र सवर्णसंज्ञायाः निर्णयः कर्तुं न शक्यते। अतः एव पश्यन्तु, तत्रैव उक्तम् उपरि न तावदाद्यः। अतः न तावदाद्यः इति प्रथमं पक्षमादाय एतावता अस्माभिः विचारः कृतः। अधुना किं कथयति? न द्वितीयः इति अधुना उच्यमानं वर्तते। नाम द्वितीयोऽपि न इति तत्र कथयति। तर्हि द्वितीयः कः पक्षः? उपरि उक्तमासीत् खलु, उत यावत् स्थानसाम्यम् इति। नाम अथवा पूर्णतया एव स्थानसाम्यम् अपेक्षितम् इति वा? तस्य कृते अपि मास्तु इति वदन्नस्ति। तर्हि कथं? समस्या खलु। नाम भवता उक्तम् इकारस्य एकारस्य तत्र समानता, नाम उच्चारणस्थानसमानता न भवति। कुतः? यत्किञ्चित् स्थानसाम्यम् आदाय तत्र नाम यत्किञ्चित् स्थानसाम्यम् आदाय सवर्णसंज्ञा वक्तुं न शक्यते। तत्र भवत्येव इत्यत्र वा तद्वान् इत्यत्र वा आपत्तिः, तत्र अनिष्टता भवति, अनिष्टप्रयोगाः जायन्ते इति खलु। अतः तथा वक्तुं न शक्नुमः वयम् इति प्रतिपादितं। परन्तु एषः कथयन्नस्ति, नैव द्वितीयः अपि पक्षः तत्र वक्तुं न शक्यते इति वदन्नस्ति एषः। नाम पूर्णतया यावत् स्थानसाम्यं, नाम समग्रं स्थानसाम्यम् आदाय अपि अस्माभिः तत्र निर्णयः कर्तुं न शक्यते इति कथयति। तर्हि कथयति न द्वितीयः, द्वितीयोऽपि न। किमर्थं न? तत्र आदौ समस्याः कथयिष्यति, पश्चात् सर्वान्ते गत्वा अस्माकं कृते सिद्धान्तं बोधयिष्यति यद्भवद्भिः किं तर्हि अङ्गीकर्तव्यम् इति। समीचीनं। कथयति
न द्वितीयः नाम द्वितीयोऽपि पक्षः अत्र स्वीकर्तुं न शक्यते। तथा सति नाम यदि यावत् स्थानसाम्यं स्वीक्रियते नाम पूर्णतया उच्चारणस्थानसाम्यं यदि स्वीक्रियते तर्हि तथा सति किं कथयति कङयोः नाम कवर्गस्य प्रथमः वर्णः क इति वर्णः ङ तस्यैव अन्तिमः पञ्चमः वर्णः कङयोः कण्ठस्थानसाम्ये अपि एवं किल उभयोः उच्चारणस्थानं किम् अस्ति कण्ठस्थानं वर्तते। ङकारस्य नासिकास्थानाधिक्येन सावर्ण्याभावापत्तौ किं कथयति नासिकास्थानाधिक्येन सावर्ण्याभावापत्तौ नाम सावर्ण्यं न भवति उक्तं खलु उत यावत् स्थानसाम्यम् इत्युक्तं खलु। इदानीम् उपरि तु तत्र इकारस्य नाम यस्मिन् पक्षे अस्माभिः एवं चर्चितं किं चर्चितं नाम यत्किञ्चित् स्थानसाम्यम् आदाय तर्हि इकारस्य तत्र तालुस्थानम् एकारस्य कण्ठतालु इति भवति स्म। अतः तत्र तु यत्किञ्चित् स्थानसाम्यम् आदाय सवर्णता वक्तुं न शक्यते आपत्तिः भवति भवत्येव इत्यादिषु। अत्र उच्यमानं वर्तते यदि द्वितीयः नाम यावत् स्थानसाम्यं यदि स्वीक्रियेत तर्हि यतः अस्माभिः पठितं खलु तत्र अकुह विसर्जनीयानां कण्ठः इति खलु पठितं नाम क ख ग घ ङ एतेषां कण्ठः इति उच्चारणस्थानं भवति इत्येव उक्तं साक्षात् आदौ तु। कवर्गे विद्यमानस्य ङकारस्य नासिका इत्यपि उच्चारणस्थानं भवति इति तु अस्माभिः पश्चात् पठितं वा न वा। अतः कथयति शृण्वन्तु तथा सति नाम यदि यावत् स्थानसाम्यमादाय निर्णयं यदि कुर्मः तर्हि कङयोः नाम ककारः ङकारः कण्ठस्थानसाम्ये अपि नाम उभयोः कण्ठस्थानसाम्यत्वं भवति तथापि ङकारस्य क ख ग घ ङ नासिकास्थानाधिक्येन नाम नासिका इति उच्चारणस्थानस्य तस्य आधिक्यं वर्तते सावर्ण्याभावापत्तौ नाम सावर्ण्यं न स्यात् सावर्ण्यस्य अभावः स्यात् चोः कुः इत्यनेन सूत्रेण चवर्गस्य स्थाने कवर्गादेशः क्रियते पदान्ते झलि परतः च। क्विन् प्रत्ययस्य कुः नाम क्विन् प्रत्ययस्य कुः इति यद्वर्तते तेन तत्र नकारस्य नाम कवर्गस्य स्थाने तत्र चोः कु चवर्गस्य स्थाने कवर्गादेशः एव क्रियते केन क्विन् प्रत्ययस्य कुः इत्यनेन। अतः किं कथयन्नस्ति एतद् पश्यामः इतोपि विस्तरेण अग्रे पश्यन्तु। क्विन् प्रत्ययस्य कुः इत्यत्र ङकारस्य ग्रहणानापत्य नाम ङकारस्य ग्रहणं न भविष्यति। क्विन् प्रत्ययस्य कुः इत्यनेन कु क ख ग घ ङ कु इत्यनेन ङकारस्य ग्रहणं न स्यात्। ग्रहणानापत्य प्राङ् इत्यादौ नुमो नकारस्य क्विन् प्रत्ययस्य इति कुत्वेन ङकारानापत्तेः इत्यस्य अर्थम् अहं बोधयामि सरलतया बोधयामि तद्भवन्तः शृण्वन्तु। आदौ तत्र किञ्चित् क्विन् प्रत्ययस्य कुः इत्यस्य सूत्रस्य पृष्ठभूमिः भवति ज्ञातव्या। क्विन् प्रत्ययस्य कुः इति सूत्रं किं कथयति चेत् क्विन् प्रत्ययस्य सर्वत्र पदान्ते कुत्वं भवति इत्युच्यते। अथवा क्विन् प्रत्ययः यस्मात् नाम यस्मात् क्विन् प्रत्ययः विहितः भवति तस्य कवर्गाः इति अन्तादेशः भवति कदा पदान्ते इति अर्थः वर्तते कस्य क्विन् प्रत्ययस्य कुः इत्यस्य सूत्रस्य। अर्थात् पुनः कथयामि यस्मात् तत्र क्विन् प्रत्ययस्य विधानं कृतं भवति क्विन् प्रत्ययस्य सर्वलोपः भवति किमपि नावशिष्यते तस्मात् तस्य नाम यस्मात् क्विन् प्रत्ययः विहितः भवति तस्य कवर्गान्तादेशः भवति कदा पदान्ते सति क्विन् प्रत्ययस्य कुः इत्यस्य सूत्रस्य अयम् अर्थः भवति। अस्तु तत्र ग्रन्थकारेण
यः विचारः अत्र आरब्धः वर्तते, नाम व्याख्यात्रा यः विचारः अत्र आरब्धः वर्तते, नाम वयं किं चिन्तयन्तः स्मः, नाम तत्र यावत् स्थानसाम्यमपि तत्र स्वीकर्तुं न शक्यते इति उच्यमानम् अस्ति। अतः अस्य विचारस्य अवगमनाय क्विन् प्रत्ययस्य कुः इति एकं यत् सूत्रं वर्तते तस्य सामान्येन अर्थज्ञानम्, अपि च एकः प्रयोगः वर्तते, सः प्रयोगः भवति प्राङ् इति। प्राङ् यत् अत्र एतेन पङ्क्तौ चर्चितः एव अस्ति, तस्य रूपाणि एवं भवन्ति। प्राङ् प्राञ्चौ प्राञ्चः, प्राञ्चं प्राञ्चौ प्राचः, एवं रीत्या रूपाणि तस्य भवति। प्रथमाविभक्तेः एकवचने प्राङ् इति प्रयोगः भवति। समीचीनं। तत्र एवं रूपसिद्धिः भवति। भवन्तः यदि पुरतः टिप्पणीपुस्तिकां लेखनीं च स्वीकृत्य लिखन्ति तर्हि भवताम् इतोपि स्पष्टता स्यात् अस्मिन् विषये इति अहं भावयामि। प्र उपसर्गपूर्वकात् अञ्चु इति धातुः भवति। अञ्चु इत्यस्य धातोः अञ्च् इति अवशिष्यते। उकारस्य इतसंज्ञा भवति, लोपः भवति। का स्थितिः? प्र अञ्च्, चकारः तत्र हल् रूपः, सवर्णदीर्घः भवति। प्र अञ्च् अनयोः मध्ये प्राञ्च् इति भवति। समीचीनं। ततः क्विन् इति प्रत्ययः भवति। क्विन् प्रत्ययः अग्रे तद्धितेषु अस्माभिः पठिष्यते, तेन तस्य अत्र विधानं भवति। ऋत्विग्दद्रिगस्रग्दिगूष्णिगञ्चयुजिकुञ्चाञ्च प्रायः इत्यनेन सूत्रेण। अस्तु, तथापि विस्तरेण वयम् अग्रे पठिष्यामः। आम्, तर्हि का स्थितिः जाता? प्राञ्च् क्विन्। क्विन् इत्यत्र क्विन् इति कृतप्रत्ययः इति कृत्वा एषः प्रत्ययः कर्तरि वा कर्मणि वा अथवा कस्मिंश्चित् अर्थविशेषे, कृतप्रत्ययाः त्रिषु अर्थेषु भवन्ति, कर्तरि, कर्मणि अपि च भावे। तेषु कस्मिन् अर्थे भवति तत्सर्वं वयम् अग्रे पठिष्यामः कृदन्तप्रकरणे एव। अतः प्र उपसर्गपूर्वक अञ्चधातोः यदा क्विन् इति प्रत्ययः कृतः तदा इदानीं कृदन्तत्वात् अत्र प्रातिपदिकं सम्पन्नं भविष्यति। एवं तर्हि का स्थितिः अस्ति? प्राञ्च् क्विन्। क्विन् यः वर्तते तस्य सर्वलोपः भवति। ककारस्यापि इतसंज्ञा भवति, नकारस्यापि इतसंज्ञा भवति, इकारः अपि तत्र गच्छति, वकारः इत्यस्य वेरप्रयुक्तस्य इत्यनेन लोपः भवति। तस्य लोपः भवति, परन्तु तस्य कश्चन धर्मविशेषः तत्र प्रत्ययलक्षणत्वेन तत्र तिष्ठति। प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन तदपि वयम् अग्रे पठिष्यामः। अतः का स्थितिः? तर्हि प्राङ् इति वर्तते, प्राञ्च् इति वर्तते। तदनन्तरम् अत्र किं क्रियते इति चेत् प्राञ्च् इत्यवस्थायाम् एकं सूत्रं वर्तते, अनिदितां हल् उपधायाः क्ङिति इत्यनेन अत्र अञ्च् इति धातौ यः नकारः वर्तते, वस्तुतः मूलावस्थायां नकारः एव भवति, ततः परं तस्य स्थाने ञ इति वर्णः आगच्छति, तस्य नकारस्य लोपः भवति। का स्थितिः जायते? प्राच् इति, प्राच् क्विन्। क्विन् इत्यस्य लोपः कृतः वर्तते, तथापि प्रत्ययलक्षणत्वेन सः तत्र तिष्ठति, न दृश्यते परन्तु तिष्ठति। अस्तु, तर्हि प्राच् इति जातं। ततः अग्रिमं कार्यम् अत्र किं भवति? उगिदिचां सर्वनामस्थाने इत्यादिना सूत्रेण अत्र नुम् भवति, सुप्रत्ययः अपि आगच्छति। सु, प्राच् इत्यस्मात् सु इति प्रत्ययः प्रथमविभक्तेः एकवचने आगच्छति। उगिदिचाम् इत्यनेन स्तः इत्यनेन नुम् आगमः भवति। का स्थितिः जायते तर्हि? नुम् च मिदचोन्त्यात् इति परिभाषाबलात् प्रा इत्यस्य आकारानन्तरम् आगत्य तिष्ठति। का स्थितिः जायते? प्रा न च इति, प्रा न च सु इति स्थितिः जायते। प्रा न च सु इत्यवस्थायां तत्र सु इत्यस्य प्रत्ययस्य लोपः भवति। एकं सूत्रं वर्तते, हल्ङ्याभ्यो दीर्घात् सुतिस् पृक्तं हल्। समीचीनं। किं लभ्यते? प्रा न च एतावदेव लभ्यते। ततः अग्रिमं कार्यं किं भवति? अस्माकं सविधे का स्थितिः लब्धा वर्तते? प्रा न च इति। अग्रे सूत्रं प्रयुज्यते, संयोगान्तस्य लोपः इत्यनेन सूत्रेण तत्र चकारस्य लोपः भवति। प्रा न इति स्थितिः अवशिष्टा भवति। प्रा न इत्यवस्थायां
तत्र इदं सूत्रं यद्वर्तते, किं सूत्रं? क्विन् प्रत्ययस्य कुः, तेन सूत्रेण प्रान् इत्यत्र यः नकारः वर्तते, एवं खलु, तस्य नकारस्य स्थाने कवर्गः अन्तादेशः क्रियते। समीचीनं। नाम तथा दध न इति वर्णः अस्ति प्रान् इति, स च कथं लब्धः इति सर्वापि प्रक्रिया अधुनैव अस्माभिः चर्चिता। तस्य नकारस्य स्थाने क्विन् प्रत्ययस्य कुः इत्यनेन कवर्गादेशः क्रियते। किं कथयति तत् सूत्रं पुनः शृण्वन्तु। क्विन् प्रत्ययः यस्मात् विहितः, अस्माभिः कस्मात् विहितः क्विन् प्रत्ययः? प्रान् इत्यस्मात् विहितः। नाम मूले तु प्राञ्च इति आसीत्, तस्मात् विहितः। अतः इदानीम् आहत्य लोपादिकं सर्वं कृत्वा प्रान् इति, नाम हलन्तः न इति वर्णः तत्र वर्तते, प्रान् इति अवशिष्टम् अस्ति अस्माकं सविधे। अतः प्रान् इत्यत्र यः वर्तते नकारः, सः नाम तस्मात् क्विन् प्रत्ययः अस्माभिः विहितः आसीत् इति कृत्वा तस्य कवर्गः अन्तादेशः भवति। नाम तस्य अन्ते यः वर्तते न इति वर्णः, तस्य स्थाने कवर्गादेशः भवति इति। नकारस्य तत्र नाम क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वमेव विधीयते, नाम कवर्गत्वमेव विधीयते। तर्हि कवर्गः अन्तादेशः भवति, नाम अस्य नकारस्य स्थाने कवर्गः भवति इति उच्यते। तर्हि कवर्गेषु अपि कः वर्णः अस्य स्थाने आगत्य तिष्ठति इति चेत् यः अनुनासिकस्थानीयः वर्तते सः अस्य स्थाने आगत्य तिष्ठति। सः कः? क ख ग घ ङ इति। अत्रैव अस्माकं सिद्धान्तेन सह अत्र सम्बन्धः वर्तते, यः सिद्धान्तः अधुना अत्र कौमुद्यां चर्च्यमानः वर्तते। अतः पुनः अत्र अवधानं कुर्वन्तु। पुनः कथयन्नस्मि, प्रान् इत्यत्र नकारस्य स्थाने क्विन् प्रत्ययस्य कुः इत्यनेन कः आदेशः विहितः? कवर्ग आदेशः विहितः। तेन एवं न उच्यते यत् ङकारः एव आगच्छति, कवर्गः एव विहितः। कवर्गे अपि विद्यमानः क ख ग घ ङ इति अनुनासिकवर्णः तस्य नकारस्य स्थाने आगच्छति, अन्यवर्णाः न आगच्छन्ति। कुतः? क ख ग घ एते चत्वारः अपि वर्णाः अनुनासिकस्थानीयाः न वर्तन्ते। तत्र ङ पञ्चमः यः अस्ति ङ इति वर्णः, सः क ख ग घ ङ इति सः एव नकारस्य स्थाने आगत्य तिष्ठति। अतः उदाहरणं सिद्धं भवति, किं? प्राङ् इति। समीचीनम्। एषा रूपसिद्धिः मया अत्रैव भवतां कृते किमर्थम् उक्ता? नाम भवत्सु श्रोतृषु ये तत्र कदाचित् पठनसमये अग्रे एतानि सूत्राणि कदाचित् पठितवन्तः अथवा श्रुतवन्तः अपि स्युः, तेषाम् अत्र किञ्चित् अवगमनं स्यात् इति एतदर्थम्। इदानीं भवतां पुरतः टिप्पणीपुस्तिकायां समग्रापि रूपसिद्धिः प्राङ् इत्यस्य वर्तते। अधुना वयम् अत्र विचारं प्रति आगच्छामः, अपि च अत्र लिखितेन सिद्धान्तेन यत् अस्माकं कृते बोधयितुम् इष्यते तद्वयम् अवगच्छामः। पश्यन्तु, अत्र विचारः प्रचलति न द्वितीयः इत्यतः आरभ्य, नाम द्वितीयः पक्षः अपि नाङ्गीकर्तुं शक्यते। कुतः? द्वितीयः पक्षः कः वर्तते? नाम यावत् स्थानसाम्यम् इत्यपि तत्र तुल्यास्य प्रयत्नम् इति सूत्रे वक्तुं न शक्यते। कुतः? कथयति, तथा सति कङयोः कण्ठस्थानसाम्ये अपि, नाम ककारस्य ङकारस्य कण्ठस्थानसाम्यम् अस्ति, तथापि ङकारस्य नासिकास्थानाधिक्येन, नाम ङ इति वर्णे नासिकास्थानस्य आधिक्यं भवति, सावर्ण्याभावापत्तौ, नाम सवर्णसंज्ञा न भवति। कुतः? ङकारस्य तु अधिकम् एकम् उच्चारणस्थानं वर्तते, अतः सवर्णसंज्ञा न भवति इति। समीचीनं। चोः कुः क्विन् प्रत्ययस्य इत्यत्र, नाम चोः कुः इति नाम चवर्गस्य स्थाने कुत्वं, चवर्गस्य स्थाने कुत्वस्य एव प्रपञ्चः, नाम चोः कु इति सूत्रं यद् वर्तते, चवर्गस्य स्थाने कवर्गादेशः क्रियते। अपि च क्विन् प्रत्ययस्य कुः, समग्रं सूत्रं कथं वर्तते? क्विन् प्रत्ययस्य कुः, यद् अधुनैव अस्माभिः दृष्टम् इत्यत्र, नाम इति स्थलद्वयेपि ङकारस्य ग्रहण अनापत्या, नाम तत्र क्विन् प्रत्ययस्य कुः इत्युच्यते खलु, अतः कुः इत्यत्र तु कः वर्तते? ककारः एव वर्तते खलु, अतः तेन ककारेण ङकारस्य ग्रहणं न स्यात्। एवं खलु। कुतः?
यतः ककारः केवलः कण्ठस्थानीयः, ङकारे तु तत्र अनुनासिकाधिक्यं वर्तते। अतः कुञ् प्रत्ययस्य कुः इत्यत्र ङकारस्य ग्रहण अनापत्या, नाम ग्रहणस्य तत्र अनापत्तिः स्यात्, नाम तस्य अप्राप्तिः स्यात्, नाम ककारेण एव ङकारस्यापि ग्रहणं न स्यात् अनापत्या। किं कथयति? प्राङ् इत्यादौ यत् रूपसिद्धिः, या रूपसिद्धिः अधुनैव अस्माभिः साधिता, प्राङ् इत्यादौ नुमो नकारस्य, तत्र नुम् कथं कथं लब्धः इत्यपि अस्माभिः दृष्टं, तस्य नकारस्य क्विन् प्रत्ययस्य कुः इति कुत्वेन, नाम कुत्वं तेन विधीयते खलु। कुत्वं नाम किं? कवर्गादेशः इति। ङकारानापत्तेः, नाम ङकारस्य अनापत्तेः, ङकारस्य अनापत्तिः नाम ङकारस्य अप्राप्तिः तत्र स्यात्, तेन प्राङ् इति प्रयोगः एव न सिद्ध्येत् इति। अतः तत्र नाम यावत् स्थानसाम्यमेव स्वीकर्तव्यम् इति यदि सिद्धान्तं स्वीकुर्मः वयं, तदापि तत्र निर्वाहः न भवति, नाम अपेक्षितानि रूपाणि न सिद्ध्यन्ति। यदि अत्र ङकारः, नाम कवर्गेण ङकारस्य एव ग्रहणं न स्यात् सवर्णसंज्ञाबलात्, तर्हि ङकारः तत्र प्रान् इत्यत्र नकारस्य स्थाने ङकारादेशः एव यदि न स्यात्, तर्हि प्राङ् इति शब्दः कथं सिद्ध्येत्? प्रान् इत्येव स्यात्। प्रान् इति तु अनिष्टः प्रयोगः, इष्टः प्रयोगस्तु प्राङ् इति वर्तते इति। अतः कथयति तस्मात् स्थानसाम्यं दुर्निरूपम् इति चेत् अत्र ब्रूमः। दुर्निरूपं नाम स्थानसाम्यविषये तत्र स्थानसाम्यं दुश्शकतया अत्र नाम तस्य दुश्शकता वर्तते। दुश्शकतार्थे अत्र दुर् इति उपयुक्तः वर्तते, नाम दुर्निरूपं, नाम तत्र तस्य निरूपणम् इतोपि सम्यक्तया न जातं वर्तते। यत्किञ्चित् स्थानसाम्यं स्वीकुर्मः यदि, तदापि समस्या वर्तते। भवत्येव, तद्वान् इत्यादयः प्रयोगाः न सिद्ध्यन्ति। यावत् स्थानसाम्यं स्वीकुर्मः यदि, तदापि समस्या एव वर्तते। प्राङ् इत्यादयः प्रयोगाः न सिद्ध्यन्ति। तत्र अपेक्षितस्य तत्र नियमस्य अथवा अपेक्षितस्य तत्र व्यवस्थाविशेषस्य तत्र सम्प्राप्तिरेव न भवति, अनिष्टता जायमाना वर्तते। इति चेत् दुर्निरूपत्वम् अत्र जायमानं वर्तते इति चेत्, नाम इति यदि भवान् शङ्कां करोति, एवं शङ्कते यदि, नाम अत्र भवतः अनिर्णयः इव जायमानः अस्ति, तर्हि अत्र ब्रूमः, अत्र कथयामः अधुना सिद्धान्तम् इदानीं शृणु सम्यक्तया, तद् अग्रे उच्यमानम् अस्ति। एवं किल। अतः इदानीम् एतावत्पर्यन्तं पक्षद्वयमपि यद् उत्थापितं वर्तते व्याख्यात्रा, तस्य पक्षद्वयस्यापि यदि बुद्धौ वयं समन्वयनं कुर्मः, अत्र पुनः पुनः चिन्तनं कुर्मः, ततः परमेव अत्र अग्रे कः सिद्धान्तः उच्यमानः वर्तते, तस्य सिद्धान्तस्य स्पष्टता जायते। यतोहि एतावता वस्तुतः सर्वोपि पूर्वपक्षः एव अस्ति। तस्य नाम तत्र तदेव यत्किञ्चित् स्थानसाम्यमादाय सवर्णसंज्ञायाः निर्णयः यदि क्रियते, तर्हि अपि कष्टमेव वर्तते। नाम स्थानसाम्यमादाय स्थानसाम्यं नाम स्थानेन साम्यं, स्थानं किं तत्र उच्चारणस्थानं, तस्य साम्यमादाय तस्य साम्यस्य किं प्रयोजनं? सवर्णसंज्ञा इति प्रयोजनं खलु। यतः सवर्णत्वात् तत्र मिथः तेषां ग्रहणं भवतु, एतदर्थं तत्र स्थानसाम्यम् उच्यमानं वर्तते। परन्तु तदेव यत्किञ्चित् स्थानसाम्यमादायापि समस्या एव वर्तते। पूर्णतया स्थानसाम्यमादाय यदि तत्र वयं निर्णयं कुर्मः, तर्हि तत्रापि कस्यचित् अधिकस्य स्थानस्य नाम अतिरिक्तस्य स्थानस्य आधिक्ये सत्यपि तत्र समस्या जायमाना वर्तते। स्थानसाम्यत्वात् सवर्णत्वं न लभ्यमानं वर्तते इति एतादृशाः केचन क्लेशाः जायमानाः वर्तन्ते। अतः तत्र भाष्यस्य प्रामाण्यमादाय इदानीम् अग्रे तत्र समाधानं करिष्यते। तच्च समाधानम् अस्माकम् अतीव तत्र युक्त्या ग्रन्थकारेण करिष्यते। अतः भवन्तः तत्र
एतावत्पर्यन्तं यत् पूर्वपक्षद्वयं नाम तत्र प्रश्नद्वयम् अथवा जिज्ञासाद्वयं यद् उद्भावितं ग्रन्थकारेण तद् आदाय स्थानसाम्यत्वस्य निर्णयः एव तत्र न जायमानः वर्तते इति या समस्या एतावता उत्थापिता वर्तते तां समस्याम् एताम् आरम्भात् एतावत्पर्यन्तं भवन्तः पठन्तु। ततः परमेव अत्र किं समाधानमत्र वक्ष्यते तस्य किञ्चिद् वा अवगमनं तत्र भवितुम् अर्हति। पूर्णतया अपि कदाचित् भवेत्। अतः तदर्थं वयम् अग्रिमे पाठे प्रयत्नं करिष्यामः। अतः उच्चारणस्थानसम्बद्धः एव अयमपि पाठः अस्माकं 19 पाठः प्रवृत्तः। अग्रिमे 20 पाठे अपि अत्रत्यस्य अस्य उच्चारणस्थानविषयस्य तत्र परिसमाप्तिं विधाय वयम् अग्रिमे विचारे प्रवेक्ष्यामः। अद्यतनपाठस्य अत्रैव समाप्तिः भवति। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।